Jai Sri Krishna. This video is for Gita Olympiad 2025. I am reciting chapter number 8, Akshara Brahma Yogam. Arjuna Uvacha King Tad Brahma Kimatyatman King Karma Purushottama Ati Bhutancha Kim Proktam Adhidhaivam Kimuchyate Ati Yajnam Katam Kotra देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथञ्ज्ञोयोऽसि नियतात्मभिः श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽत्यात्ममुच्यते भूतभावोद्भवकरो विसर्गः कर्मसञ्चितः अधिभूतङ्क्षरो भावः पुरुषश्चातिदैवतम् अतियज्ञोऽहमेवात्र देहे देहभृदौ अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति समद्भावै याति नास्त्यत्र संशयः ययौ वापि स्मरन् भावन् त्यजत्यन्ते कलेवरं तन्तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मय्यर्पितमनो बुद्धिर्मामे वैष्यस्य संशयम् अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यै याति पार्थानुचिन्तयन् कविं पुराणमनुशासितारम् अनोरणीयांस्तमनुस्मरेद्यः सर्वस्य धातारमचिन्त्य रूपमादीप्य वर्णन् तमसः परस्तात् प्रयाणकाले मनसाच्छलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य संयग् सतं परं पुरुषमुपैति दिव्यं यदक्षरौ वेद विदो वदन्ति विशन्ति यद्य तयो वीतरागाः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं सङ्ग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूर्ध्याधायात्मनः प्राणम् आस्थितो योगधारणाम् ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयादित्यजन् देहं स यादि परमां गतिम् अनन्यचेतः सततै यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः अब्रह्मभुवनाल्लोकाः पुनरावर्तिनिर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तमहर्यत् ब्रह्मणो विदुः रात्रियुगसहस्रान्तान् देहोरात्रवितो जनाः अव्यक्ताद्व्यक्तयः सर्वाः प्रभवन्त्यहरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसञ्चके
भूतग्रामस एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे वा वशः पार्थ प्रभवत्यगरागमे परस्तस्मात्तु भावोऽन्यो व्यक्तो व्यक्तात् सनातनः यः स सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तोऽक्षर इत्युक्तस्तमाहुः परमां गतिं यं प्राप्य न निवर्तन्ते तत्धाम परमं मम पुरुषः स परः पार्थ भक्त्या लभ्यस्त्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततं यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाथा यान्ति तं कालौ वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरहः शुक्लषण्मासादक उत्तरायणां तत्र प्रयाथा गच्छन्ति ब्रह्मवितो जनाः धूमो रात्रिस्तथा कृष्णषण्मासा दक्षिणायनं तत्र चान्द्रमसञ्ज्योतिर्योगी प्राप्य निवर्तते शुक्लकृष्णे गतिः ह्येथे जगदः शाश्वते मते एकया यात्यनावृत्तिम् अन्यया वर्तते पुनः नैते श्रुती पार्थ जानान् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत्पुण्यफलं प्रतिष्ठम् अत्येति तत्सर्वमिदौ विदित्वा योगी परं स्थानमुपैति चाद्यम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु।